श्रीमद् रामायणे सुन्दरकाण्डे 63तमः सर्गः। ततो मूर्ध्ना निपतितं वानरं वानरर्षभः दृष्ट्वैवोद्विग्नहृदयो वाक्यमेतदुवाचः। उत्तिष्ठोत्तिष्ठ कस्मात् त्वं पादयो पतितो मम अभयं ते भवेत् वीर सर्वमेवाभिधीयताम्। स तु विश्वासितस्तेन सुग्रीवेन महात्मना उत्थाय सुमहाप्राज्ञो वाक्यं दधिमुखो ब्रवीत्। नैव क्षरजसा राजन् न त्वया नापि वालिना वनं निःसृष्टपूर्वं हि भक्षितं तच्च वानरैः ये प्रदर्शिताश्चैव वानरा वनरक्षिभिः। मधून्यचिन्तयित्वेमान् भक्षयन्ति पिबन्ति च शिष्टमत्रापविद्यन्ति भक्षयन्ति तथा परे। निवार्यमाणास्ते सर्वे भ्रुकुटिं दर्शयन्ति हि इमे हि संरप्ततराः तथा तैः सम्प्रदर्शिताः। वारयन्तो वनात् तस्मात् क्रुद्धैर्वानरपुङ्गवैः ततैस्तैर्बहुभिर्वीरैः वानरैर्वानरर्षभः संरक्तनयनैः क्रोधात् धरयः प्रविचालिताः। पाणिभिर्निहताः केचिज्जानुभिराहताः प्रकृष्टाच्च यथा कामं देवमार्गं च दर्शिताः। एवमेते हताः शूराः त्वयि तिष्ठति भर्तरि कृष्णं मधुवनं चैव प्रकामं तैः प्रवक्ष्यते। एवं विज्ञाप्यमानं तु सुग्रीवं वानरर्षभम् अपृच्छत्तं महाप्राज्ञो लक्ष्मणः परवीरः। किमयं वानरो राजन् पणवप्रत्युपस्थितः कं चातमपि निर्दिश्य दुःखितो वाक्यमब्रवीत्। एवमुक्तस्तु सुग्रीवो लक्ष्मणेन महात्मना लक्ष्मणं प्रत्युवाचेदं वाक्यं वाक्यविशारदः। आर्यलक्ष्मणसम्प्राह वीरो दतिमुखः कपिः अङ्गदप्रमुखैर्वीरैः भक्षितं मधुवानरैः। विचित्य दक्षिणामाशाम् आगतैर्हरिपुङ्गवैः नैषामकृतकृत्यानाम् ईदृशः स्यादुपक्रमः। आगतैश्च प्रमथितं यथा मधुवनं हितैः दर्शितं च वनं कृष्णम् उपयुक्तं च वानरैः। वनं यदपि बन्धं तैः साधितं कर्म वानरैः। दृष्टा देवी न सन्देहो न चान्येन हनुमता न हि अन्यः साधने हेतुः कर्मणोऽस्य हनुमतः। कार्यसिद्धिर्मतिश्चैव तस्मिन् वानरपुङ्गवे व्यवसायश्च वीर्यं च श्रुतं चापि प्रतिष्ठितं। जाम्बवान्यत्र नेता स्यात् अङ्गदश्च महाबलः हनुमां चाप्यधिष्ठाता न तस्य गतिरन्यथा। अङ्गदप्रमुखैर्वीरैः हतं मधुवनं किल वारयन्तश्च सहिताः तथा जानुभिराहताः। एतत्तर्थमयं प्राप्तो वक्तुं मधुरवाहिः। नाम्ना दतिमुखो नाम हरिप्रख्यातविक्रमः। दृष्टा सीता महाबाहो सौमित्रे पश्य तत्त्वतः। अभिगम्य तथा सर्वे पिबन्ति मधुवानराः न चाप्य दृष्ट्वा वैदेहीं विश्रुता पुरुषर्षभः। वनं दत्तवरं दिव्यं दर्शयेयुर्वनौकसः। ततः प्रहृष्टो धर्मात्मा लक्ष्मणः सह राघवः श्रुत्वा कर्णसुखां वाणीं सुग्रीववदनाच्युतां
प्राहृष्यत वृषं रामः लक्ष्मणश्च महाबलः श्रुत्वा दधिमुखस्येदं सुग्रीवस्तु प्रहृष्य च वनपालं पुनर्वाक्यं सुग्रीवः प्रत्यभाषत प्रीतोऽस्मि सोऽहं यद्भुक्तं वनं तैः कृतकर्मभिः मर्षितं मर्षणीयं च चेष्टितं कृतकर्मणाम् इच्छामि शीघ्रं अनुमत्प्रदानान् शाकामृगांस्तान् मृगराजदर्पान् द्रष्टुं कृतात्तान् सह राघवाभ्यां श्रोतुं च सीताधिगमे प्रयत्नं प्रीतिस्पीताक्षौ सम्प्रहृष्टौ कुमारौ दृष्ट्वा सिद्धार्थौ वानराणां च राजा अङ्गै संहृष्टै कर्मसिद्धिं विदित्वा बाह्वोरासन्नां सोऽधिमात्रं ननन्द प्रीतिस्पीताक्षौ सम्प्रहृष्टौ कुमारौ दृष्ट्वा सिद्धार्थौ वानराणां च राजा अङ्गैः संहृष्टैः कर्मसिद्धिं विदित्वा बाह्वोरासन्नां सोऽधिमात्रं ननन्द इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 63तमः सर्गः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।